नमः श्रीयतिराजाय विवेकानन्दसूरये सच्चित्सुखस्वरूपाय स्वामिने तापहारिणे स्वामिने तापहारिणे। सा मे वाग्देवता निवसतु वदने सर्वदा सुप्रसन्ना। योऽन्तः प्रविश्य मम वाचमिमां प्रसुप्तां सञ्जीवयत्यखिलशक्तिधरः स्वधाम्ना। अन्यांश्च हस्तचरणश्रवणत्वगादीन् प्राणान्नमो भगवते पुरुषाय तुभ्यम्। अजामेकां लोहितशुक्लकृष्णां बह्वी प्रजा सृजमानां नमामः। अजायेतां जुषमाणां भजन्ते जहत्येनां भुक्तभोगान् नुमस्तान्। कपिलाय नमस्तस्मै येनाविद्यो दधौ जगति मग्ने कारुण्यात् साङ्ख्यमयी नौरिव विहिता प्रतरणाय। सनकश्च सनन्दश्च तृतीयश्च सनातनः कपिलश्चासुरिश्चैव वोढुः पञ्चशिखस्तथा सप्तैते ब्रह्मणः पुत्राः सप्त प्रोक्ता महर्षयः। कपिलाय महामुनये मुनये तस्य शिष्याय चासुरये पंचशिखाय तथेश्वर कृष्णाय इते नमस्यामः। ओम नमः कपिलादिभ्यः सांख्य संप्रदाय कर्तृभ्य ऋषिभ्यो नमो महद्भ्यो गुरुभ्यः। ह्यः अस्माकं सांख्य दर्शनस्य अत्यन्तं सामान्यः परिचयः उपस्थापितः। अद्य भगवतः कपिलस्य परिचयम् आरभ्य चर्चा अग्रे प्रवर्तते। एवं गतदिने अस्माभिः दृष्टं कपिलस्तत्त्वसङ्ख्याता इति श्रीमद्भागवते लिखितमस्ति। भगवान् कपिलः तत्त्वानां संदिग्धत्वात् तेषां तत्त्वानां परिगणनं कृतवान्, संख्यानं कृतवान्। एतावन्ति तत्त्वानि सन्ति इति प्रतिपादितवान् स्पष्टतया। अपि च भगवता कपिलेन अस्माकं मनुष्य जीवनस्य परमपुरुषार्थ विषये स्पष्टः विनिर्देशः दत्तः। स च भवति आत्यन्तिक दुःख निवृत्तिः। अस्याः आत्यन्तिक दुःख निवृत्तेः उपायत्वेन भगवता कपिलेन यः उपायः उक्तः भवति व्यक्ताव्यक्तज्ञ विज्ञानम् इति। व्यक्तम अव्यक्तम ज्ञः इति वस्तुत्रयम्। व्यक्तम नाम इंद्रियगोचरं जगत्। जगति यद्यदस्माभिरुपलभ्यते तत्सर्वं केवलम् इन्द्रियगोचरम् इति न वदामः, यतः इन्द्रियाणि अपि व्यक्तानि एव। तन्नाम सृष्टौ उपलभ्यमानानि भुज्यमानानि जीवैः भोग्य विषयत्वेन
भोग उपकरणत्वेन च यानि तत्वानि वर्तन्ते तानि सर्वाणि व्यक्तानि। तस्य कारणभूता प्रकृतिः अव्यक्तम्। व्यक्ताव्यक्ताभ्यां ज्ञस्य ज्ञ इति शब्दस्य जानाति इति विग्रहे अथवा इति तात्पर्यतः ज्ञा इति धातोः क प्रत्यये सिद्ध्यति। एवञ्च यः जानाति ज्ञानवान् नित्यशुद्ध बुद्ध मुक्त स्वभावः चित् स्वरूपः आत्मा। व्यक्ताव्यक्तेभ्यः तत्त्वेभ्यः नित्यशुद्ध बुद्ध मुक्त स्वभावस्य चित् स्वरूपस्य आत्मनः पार्थक्य ज्ञानम्। तत्र विज्ञानम् इति शब्दस्य उपयोगः कृतः वर्तते। अनुभवारूढं ज्ञानं विज्ञानम् इति कथ्यते। यत्तु सामान्यतः इंद्रियादिभिः परोक्षतः वा ज्ञातं तत्त्वं तत् ज्ञानम् इंद्रियादिभिः ज्ञायते अथवा परोक्षतः ज्ञायते, अनुमानेन आप्तेन तत् ज्ञानं भवति। यत्तु अनुभवारूढं भवति तत् भवति विज्ञानम्। ज्ञानं विज्ञान सहितम् इति श्रीमद्भगवद्गीतायाम् उच्यते। तथा प्रकृतितः प्राकृत विषयेभ्यश्च चित् स्वरूपस्य आत्मनः पार्थक्यं शास्त्रादिभिः उपदिष्टं तद यदा अनुभवारूढ़ं भवति तदा व्यक्ताव्यक्तज्ञ विज्ञानं संभवति, तदेव आत्यंतिक दुःख निवृत्तेरुपायो भवति इति भगवान् कपिलः। यथा गतदिने बहुधा चर्चितम्, अनेन सांख्यदर्शनेन अन्यानि दर्शनानि कथं प्रभावितानि। सर्वेषु अपि मोक्ष विषयक दर्शनेषु येषु दर्शनेषु मोक्षः विचार्यते तत्र सर्वत्रापि आत्मनः चित् स्वरूपस्य तत्त्वस्य अचित् स्वरूपेभ्यः जडेभ्यः प्राकृतेभ्यः पृथक्तया ज्ञानमेव मोक्षस्य उपायः इति स्वीकृतं। तत्र प्राकृत पदार्थानां लक्षणानि आत्मनः लक्षणानि इत्येतेषु विषयेषु अवान्तर भेदाः वर्तन्ते चेदपि अन्ततो गत्वा नित्यानित्य वस्तुनोः अथवा नित्यानित्य वस्तूनां पार्थक्य ज्ञानमेव मोक्षस्य उपायः स च सर्वविध दुःखस्य निवृत्तिभूतं स्थानमिति सर्वेषु अपि दर्शनेषु निस्संदिग्धं स्वीकृतं तत्त्वम्। अतः आत्यंतिक दुःख निवृत्ति रूपस्य अस्य मोक्षस्य अपि च तादृशस्य मोक्षस्य साधनोपायस्य इदं प्राथम्येन उपदेशः भगवता कपिलेन कृतः वर्तते। तादृशस्य कपिलेषु श्रुति पुराणादिषु भृशं स्तुतिः श्रूयते। कोऽसौ कपिलः एवं उच्यते। भगवान्
स्वयं आत्मानं कपिलत्वेन ख्यापयति। विष्णु सहस्रनाम स्तोत्रम यद महाभारतांतर्गतं विद्यते यच्च भीष्म पितामहेन युधिष्ठिराय उपदिष्टं तत्र सप्ततितम श्लोके महर्षि कपिलाचार्यः इति श्रूयते। अस्य विषये भगवान शंकराचार्यः व्याख्याति। कपिलश्चासौ सांख्यस्य शुद्ध तत्व विज्ञानस्य आचार्यः इति। अयं कपिलः कीदृशः? तत्र भगवान शंकरोऽपि कथयति शुद्ध तत्व विज्ञानस्य अयम् आचार्यो भवति। एवंच भगवता शंकरेणापि भगवतः कपिलस्य शुद्ध तत्व विज्ञानोपदेशकत्वं स्फुटं निस्संदिग्धं स्वकीय भाष्ये प्रतिपादितं वर्तते। श्री भगवान गीतायां आत्मनः विभूतिं प्रतिपादयन् सिद्धेषु आत्मानं कपिलं जेगीयते। सिद्धानां कपिलो मुनिः इति भगवद्वचनम्। सिद्धाः के भवन्ति? तत्र विभिन्न संप्रदायेषु गीतायाः यद् व्याख्यानं दृश्यते अद्वैत विशिष्टाद्वैत द्वैत पुष्टिमार्गीयादिषु गौड़ीय वेदांतादिषु अपि बहुत्र सिद्ध शब्देन समानः अर्थः स्वीकृतः वर्तते। कः अर्थः? तत्र भगवान शंकराचार्यः वदति जन्मनैव धर्म ज्ञान वैराग्यैश्वर्यातिशयं प्राप्ताः सिद्धाः। ये जन्मना एव धर्मं ज्ञानं वैराग्यम ऐश्वर्यं च अतिशयेन प्राप्ताः सन्ति। इत्युक्ते साधनान्तरं विना एव प्रयत्नं विना एव मधुसूदन सरस्वती पादाः इतोपि स्पष्टतया वदति जन्मनैव विना प्रयत्नम् अकृत्वा धर्मं ज्ञानं वैराग्यम् ऐश्वर्यं च प्राप्तः अधिगत परमार्थः तादृशाः भवन्ति सिद्धाः। एतादृशेषु सिद्धेषु भगवान आत्मानं कपिलत्वेन वर्णयति। एवं सिद्धाः केचन अन्येपि सन्ति किन्तु कपिलः तेषु आद्यः। अतः आदि विद्वान् इति तस्य भृशं प्रशस्तिः श्रूयते। विशिष्टाद्वैत सिद्धान्ते गीतायाः व्याख्यानम् उपस्थापयन्तः वेदांत देशिकाचार्याः अपि सिद्ध शब्दस्य इत्थमेव व्याख्यानं प्रस्तौति। पूर्व संचित सुकृत विशेषवशात् जन्म प्रभृति सिद्ध अणिमाद्यैश्वर्याः जन्मनः एव येषां विविधानि ऐश्वर्याणि सिद्धानि। कथम इत्युक्ते पूर्व संचित सुकृत विशेषवशात्
अस्मिन् जन्मनि पुनः प्रयत्नः नापेक्षितः भवति। कथं सः सिद्धेषु श्रेष्ठः, यतः अयं कपिलः कस्यचिदपि मानुषस्य गुरोः उपदेशं विना एव कैवल्याख्यं मोक्षम् अध्यगमत्। एतादृशं वर्णनं श्रीमद्भागवते उपलभ्यते। तदन्ये येऽपि सिद्धाः सन्ति तेषां क्वचित् गुरूपदेशः अवलोकितः भवति। मानुषस्य गुरोः उपदेशः कपिलस्य तथा नास्ति। श्वेताश्वतरोपनिषदि उपनिषच्छ्रुतौ अपि एवं श्रूयते। ऋषिं प्रसूतं कपिलं यस्तमग्रे ज्ञानैर्बिभर्ति जायमानं च पश्येदिति मंत्रः। तत्रापि अस्य मंत्रस्य भाष्ये विविध भाष्यकाराः अत्र सांख्य तत्व प्रवक्तुः कपिलस्य स्तुतिं करोति। अत्र च मंत्रे अयं कपिलः ज्ञानेन पुष्टः वर्तते, भूतं भविष्यं च सर्वं जानाति इति तादृशः अयं कपिलः अस्ति, तादृशः ऋषिः वर्तते इति श्रुतौ अपि वर्णनम्। अयं कपिलः वस्तुतः भगवतः विष्णोरवतारः। मनुष्याणाम् आत्मज्ञानोपदेशाय अयम् अवतारः भगवतः। तन्नाम मनुष्याणां कृते आत्मतत्त्वस्य उपदेशार्थं भगवान् कपिलरूपेण अवततार। श्रीमद्भागवते श्रूयते कपिलस्तत्त्वसंख्याता। एतत् पूर्वम् अस्माभिः आलोचितं। ततः अग्रे वदति भगवान् आत्ममायया स्वयं अजः सन्नपि नृणाम् आत्मप्रज्ञप्तये जातः वर्तते। भगवान् स्वयं अजः, स्वयं भगवान् अजः आत्ममायया नृणाम् आत्मप्रज्ञप्तये साक्षात् तत्वसंख्याता कपिलः जातः। भगवान् एव स्वयं अजस्सन्नपि मनुष्याणाम् आत्मज्ञानोपदेशाय साक्षात् कपिलरूपेण अवतीर्णः भवति इति श्रीमद्भागवत वचनम्। एतेन अयं भगवान् विष्णुः अयं भगवान् कपिलः भगवतोः विष्णोः एव अवतारः इत्यपि प्रतिपादितः भवति। ईदृशः एव अर्थः महर्षि कपिलाचार्यः इति विष्णु सहस्रनाम स्तोत्रे यः श्लोकः तस्य व्याख्यानावसरे गौड़ीय वैष्णव दर्शन इत्युक्ते अचिन्त्य भेदाभेद दर्शन सम्मत गीता भाष्यादिषु अपि सुस्पष्टमुल्लिख्यते। महर्षि कपिलाचार्यः इत्यनेन भगवान् स्वावताराणां वर्णनं करोति।
महर्षि कपिलाचार्यः ततः अग्रे कृतज्ञो मेदिनीपतिः इत्यादि अस्ति। तत्र मेदिनीपति शब्देन वराहावतारस्य वर्णनम् इत्येवं रूपेण ततः अग्रे पृष्ठे च केषुचित् श्लोकेषु विविध अवताराणां वर्णनमस्ति इति तत्र गीताभाष्ये। तात्पर्यमस्ति तत्र गीताभाष्ये अपि कपिलः भगवतः अवतारः इत्येव विष्णुसहस्रनाम भाष्ये अपि नाम अचिन्त्यभेदभेदाभेद संप्रदाये यद् भाष्यं स्वीकृतं तत्र महर्षिः कपिलः भगवतः अवतारः इति स्वीकृतः वर्तते। तत् भागवतस्य सम्मतेः एव। इदानीं भगवान् गौडपादः सः सांख्यकारिकायाः व्याख्यानकर्ता। सः लिखति स्वव्याख्याने कपिलस्य सहोत्पन्ना धर्मो ज्ञानं वैराग्यम ऐश्वर्यं चेति एवं स उत्पन्नः सन् अंधतमसि मज्जत् जगत् आलोक्य संसार पारंपर्येण सत्कारुण्यो जिज्ञास्यमानाय आसुरी सगोत्राय ब्राह्मणाय इदं पंचविंशति तत्वानां ज्ञानम् उक्तवान्। भगवान् कपिलः जन्मनः प्रभृति धर्मं ज्ञानं वैराग्यम ऐश्वर्यं संलभ्य एव जन्म प्राप्तवान्। तदर्थं प्रयत्नान्तरम् अनपेक्षितमासीत् तस्य। एतत् पूर्वमपि आलोचितम्। तादृशः कपिलः इदं जगत् अंधतमसि मज्जत् आलोक्य। इदं जगत् अंधतमसि मज्जति निमज्जति इति वीक्षमाणः दृष्ट्वा करुणां प्राप्य सत्कारुण्यो संसार पारंपर्येण कथं तावद् अंधतमसि इदं जगत् निमज्जति इत्युक्ते संसार पारंपर्येण अस्याः सृष्टेः प्रवाहेण अस्मात् अंधतमसः मुक्तेः उपायं जिज्ञासमानाय आसुरी गोत्रोद्भवाय ब्राह्मणाय पंचविंशति तत्वानां ज्ञानमुक्तवान्। तस्य ज्ञानादेव दुःखक्षयो भवति। यस्य ज्ञानात् दुःखक्षयो भवति। एतद् गौडपादेन सांख्यकारिका भाष्ये प्रतिपादितम्। एवञ्च इतः पूर्वम् अस्माभिः यद्यत् आलोचितं कपिलः सिद्धः इत्युक्ते जन्मन प्रभृति धर्म ज्ञान वैराग्यैश्वर्यातिशयं प्राप्तः। एतद् विविध संदर्भेषु विविधैः प्रामाणिक पुरुषैः भगवता शंकरेण गौडपादेन भगवता वेदांत देशिकेन मधुसूदन सरस्वती पादैः बहुभिः समानानि वचनानि उच्यन्ते। तस्य च इतिहास पुराणादिषु अपि समर्थनम् उपलभ्यते। श्रीमद् रामायणे वाल्मीकीये रामायणे अपि अस्य कपिलस्य वर्णनं प्राप्यते। तत्र रामायणस्य बालकाण्डे यत्र सगरस्य पुत्राः अश्वमेधस्य हयम् अश्वमेधस्य अश्वम् अनुसन्धित्सवः
पूर्वां दिशं गतवन्तः तेषां विषये वर्णनं कुर्वन् भगवान् वाल्मीकिः कथयति ते तु सर्वे महात्मानो भीमवेगा महाबलाः ददृशु कपिलं तत्र वासुदेवं सनातनम् इत्युक्ते यत् पूर्वं श्रीमद्भागवते प्रतिपादितं व्यासकृतौ यच्च महाभारतादिषु प्रतिपादितं तस्य समर्थनं वाल्मीकीय रामायणेऽपि वर्तते कपिलं वासुदेवं सनातनमिति वदति भगवान् वासुदेव स्वयं सनातनः वासुदेवः नित्यः विष्णुः स एव कपिलः अभूत् इति वाल्मीकीय रामायणेऽपि वर्तते तत्र रामायणस्य प्रसिद्धासु टीकासु अपि कपिलस्य भगवदवतारत्वं सूचितं भवति तिलकटीकायां तत्र कपिलं कपिलरूपधारिणं वासुदेवम् इति वदति इत्युक्ते यः वासुदेवः यः विष्णुः कपिलरूपं धृतवान् अस्ति तादृशः अवतारः सनातनं नित्यसिद्धं कपिलं कपिलरूपवन्तं वासुदेवं ददृशुः इति शिरोमणि टीकायां भूषण टीकायां कपिलं कपिलावतारम् इत्युक्ते तत्र रामायणस्य टीकाकर्तारः अपि कपिलम् अवतारत्वेनैव व्याख्याति रामायण व्याख्यानावसरे एवञ्च रामायणे महाभारते श्रीमद्भागवते अपि च श्रुतौ श्वेताश्वतर श्रुतौ अपि कपिलस्य इत्थं स्तुतिः अस्माभिः अवलोक्यते। इदानीम् अस्माकं स्पष्टमेदं ज्ञानमस्ति सर्वत्र इत्थं श्रूयते गंगासागर संगमे भगवतः कपिलस्य आश्रमः आसीदिति सगरपुत्राः तत्रैव तस्य दर्शनं प्रापुः इति श्रूयते। कोयं गंगासागर संगमः किं तत् स्थानम् इत्यादि विषये सम्प्रति तद् वास्तविकं स्थानं किम् अस्ति इति न ज्ञायते यद्यपि यत्र भगवती गंगा सागरेण सह मिलति तत्रैव कपिलस्य आश्रमः आसीत् इति सम्प्रति अपि किंवदन्ती अस्ति सम्प्रति अपि तत्र कपिलाश्रमः इति वर्तते मन्दिरादिकमपि तत्र अस्ति किंतु ज्ञानधारायाम् अस्य गंगासागरस्य अन्यथा व्याख्यानं श्रूयते। गंगा नाम निरवच्छिन्नतया प्रवहमाना ज्ञानधारा गंगा भवति पवित्रा नदी निरवच्छिन्नं प्रवहति तस्मिन् प्रवाहे स्नानं कृतवतः जनस्य सर्वविधं किल्बिषं नष्टं भवति सर्वविधः कल्मषः नष्टः भवति इति संप्रदायः वर्तते। अपि च गंगायाः अपवित्रता कथमपि न संभवति तस्य ज्ञानधारायाः अपवित्रता कथमपि न संभवति। श्री भगवान अपि गीतायां वदति ज्ञानं ज्ञानात् पवित्रमन्यत् किमपि नास्ति इति भगवान् अपि कथयति। अतः इयं या ज्ञानधारा नित्यं प्रवहति सृष्टेः आदौ सृष्टेः प्रलयात् परमपि या ज्ञानधारा भगवन्तमाश्रित्य चैतन्यमाश्रित्य ब्रह्म आश्रित्य अथवा ब्रह्म रूपेण भगवद रूपेण वा अवतिष्ठते सा एव ज्ञानधारा तस्याः ज्ञानधारायाः यद मनुष्य ग्राह्यं रूपं तदेव गंगापदेन अत्र द्योत्यते।
तया च ज्ञानधारया तेन च ज्ञानेन सच्चिदानंद स्वरूपः ईश्वरः आत्मा नित्यचेतनं तत्त्वमुपलभ्यते तेन एव मोक्षः समधिगतो भवति। अतः सागरः सच्चिदानंद समुद्रः नित्यचेतनं तत्त्वम् एतत् ज्ञानधारा नित्यचेतन तत्त्वयोः संगम स्थले भगवान कपिलः तिष्ठति। अतः स एव आदि विद्वान् स एव ऐदं प्राथम्येन इमां ज्ञानधारां मनुष्येभ्यः वितीर्णवान् उपदिष्टवान्। स एव इमां ज्ञानधारां वितरितुम् अवतार रूपेण जगति समागतः इति कृत्वा गंगासागरयोः संगमे कपिलः वर्तते। इत्थं संप्रदायविदः व्याख्यान्ति। ईदृशः भगवान् कपिलः आत्मतत्त्व ज्ञात्वा जन्मनः आरभ्य पूर्व संचित सुकृत विशेष वशात् प्रयत्नं विना धर्म ज्ञान वैराग्यैश्वर्यातिशयं प्राप्तः मनुष्याणाम् आत्मतत्व ज्ञानाय तादृशस्य आत्यंतिक दुःख निवृत्तेरुपायभूतस्य व्यक्ताव्यक्त ज्ञा विज्ञानस्य उपदेशं कृतवान्। तदेव ज्ञानं परंपरया सम्प्रति अपि सांख्य रूपेण प्रवर्तते। विविधेषु दर्शनेषु सा ज्ञानधारा भिन्न भिन्न रूपेण पराकाष्ठामपि प्राप्तवती वर्तते। एवं भगवतः कपिलस्य श्रुति स्मृत्यादिषु विद्यमानः यः परिचयः अस्माभिः लभ्यते तद्विषये किंचिदिव आलोच्य अग्रे अस्य सांख्य तत्त्वस्य या परंपरा वर्तते दर्शनस्य आचार्य परंपरा तद्विषये ईषत् वर्णनम्। श्रीमद्भागवते एवं वर्णना उपलभ्यते। भगवान् कपिलः महर्षेः कर्दमस्य पुत्रत्वेन भगवत्याः देवहूतेः गर्भात् जातः। तादृशस्य अवतार जनन्याः देवहूतेः आत्मतत्व ज्ञाने उन्मुखता जाता। सा आत्मतत्त्वं ज्ञातुम् उत्सुका अभवत्। अस्मात् संसारात् मुक्तिं कांक्षमाणा सा स्वपुत्रं कपिलं सर्वतत्त्वज्ञातारम् आत्मतत्व विषये उपदेशं प्रार्थितवती। तदा भगवान् कपिलः स्वजनन्यै
देवहूतये इदम् आत्मतत्त्वम् उपदिष्टवान् इति श्रीमद्भागवते वर्णना लभ्यते। न केवलं वर्णना लभ्यते, तत्र देवहूतिं प्रति भगवतः कपिलस्य उपदेशाः अपि विस्तृततया वर्णिताः वर्तन्ते। एवञ्च श्रीमद्भागवते तादृशस्य दर्शनस्य, कपिलप्रोक्तस्य दर्शनस्य सम्यग् उपदेशोऽपि स्पष्टतया विधृतः भवति। किन्तु अस्याः देवहूतेः सकाशात् केनचित् शिष्यपरम्परा क्रमेण इदं ज्ञानं लब्धमिति वर्णनं तु न लभ्यते। किन्तु अयं कपिलः न केवलं स्वमात्रे स्वजनन्यै उपदेशं दत्तवान्, अन्येभ्यः अपि केभ्यश्चित् अस्य आत्मतत्त्वस्य उपदेशं कृतवान्। तद् भिन्न भिन्न स्थानेषु इत्थं वर्णितमस्ति। कपिलः आसुरये तन्त्रं प्रोवाच इति उच्यते। महाभारते शान्तिपर्वणि वर्तते। अत्राप्युदाहरन्तीमं संवादं गुरुशिष्ययोः कपिलस्यासुरेश्चैव सर्वदुःखविमोक्षणम्। कपिलः आसुरये सर्वदुःखविमोक्षणभूतम् इदं ज्ञानम् उपदिष्टवान् इति श्रूयते। श्रीमद्भागवते अपि पंचमः कपिलो नाम तत्र भगवतः अवताराणां विषये वर्णनं कुर्वन् श्रीमद्भागवतकारः वदति। पंचमः कपिलो नाम सिद्धेशः कालविप्लुतं प्रोवाचासुरये सांख्यं तत्त्वग्राम विनिर्णयम्। तत्त्वग्रामस्य निश्चायकं ज्ञानं कालेन विप्लुतम् आसुरये प्रोवाच। अतः कपिलस्य शिष्यः आसुरिः इति पुराणेतिहासे शासयोः वर्णितं भवति। भगवान् व्यासः यः योगसूत्रस्य व्याख्यानकर्ता, सः योगसूत्रस्य भाष्यं कुर्वन् वदति आदिविद्वान्। अत्र आदिविद्वान् इति पदेन अस्माभिः पूर्वमपि आलोचितम्। आदिविद्वान् इति शब्देन भगवान् कपिलः एव अत्र सांख्यपरम्परायां स्वीकृतो भवति, योगपरम्परायां च। एवञ्च आदिविद्वान् निर्माणचित्तमधिष्ठाय कारुण्याद् भगवान् परमर्षिरासुरये जिज्ञासमानाय तन्त्रं प्रोवाच। निर्माणचित्तमधिष्ठाय भगवान् आदिविद्वान् परमर्षिः कपिलः आसुरये जिज्ञासमानाय कारुण्यात् तन्त्रं प्रोवाच। यदा आसुरिः जिज्ञासां प्रकटितवान् तदा कारुण्यवशात्, एतत् पूर्वमपि अन्यत्रापि वर्णितं दृष्टं गौडपादेनापि, आसुरये इदं तन्त्रं सांख्यम् उपदिष्टवान् इति। एवञ्च कपिलस्य शिष्यः आसुरिः इत्यत्र विविधानि प्रमाणानि न केवलम् इतिहासपुराणेषु अपि च भिन्न भिन्न प्रामाणिकानां भाष्येषु अपि स्पष्टमुल्लिखितं दृश्यते। अस्य आसुरेः शिष्यः आसीत् पंचशिखः इति। तत्र एवं वर्णनं पश्यामः। यमाहुः कपिलं सांख्या परमर्षिं प्रजापतिं समन्येतेन रूपेण विख्यापयति हि स्वयम्। आसुरेः प्रथमं शिष्यं यमाहुश्चिरजीविनं पंचस्रोतसि यः सत्रम् आस्ते वर्षसहस्रकम्। सहस्रवर्षात्मक सत्रे अयम् आसुरेः शिष्यः, आसुरेः प्रथमः शिष्यः पंचस्रोतो नामके स्थाने भागं गृहीतवान्। तत्र पंचस्रोत स्थाने
तत्र उच्यते कापिलं मंडलं महत् पुरुषावस्थम अव्यक्तं परमार्थं न्यवेदयत् इष्टिमंत्रेण संयुक्तो भूयश्च तपसा सुरि क्षेत्र क्षेत्रज्ञयोर्व्यक्तिं विबुधे देहदर्शनः। एतस्मिन् पंचस्रोतो नामके स्थाने वर्षसहस्र व्याप्तं सत्रं तत्र सः उपस्थितः आसीत्। तत्र उपस्थाय सः इष्टिमन्त्रेण तपसा च क्षेत्र क्षेत्रज्ञयोः ज्ञानं प्राप्तवान्। ततः अग्रे अत्रैव अग्रे शिष्यः नाम श्लोकः उच्यते आसुरिर्मण्डले तस्मिन् प्रतिपेदे तम अव्ययम् तद अव्ययम् एकाक्षरं ब्रह्म तत् आसुरिः तस्मिन्नेव मण्डले प्राप्तवान्। तत्रैव अयम् आसुरिः पंचशिखाय स्वशिष्याय उपदिष्टवान्। तस्य पंचशिखशिष्यो मानुष्या पयसा भृतः। एतद् वर्णनं कुत्र लभ्यते? महाभारते शान्तिपर्वणि वर्तते। नारद पुराणे अपि प्रायः समानाकारकाणि पद्यानि समानाकारकाः श्लोकाः उपलभ्यन्ते। एवञ्च कपिलस्य शिष्यः आसुरिः आसुरेश्च शिष्यः पंचशिखः इति एवं रूपेण इतिहास पुराणेषु वर्णनम् उपलब्धं भवति। इदानीं या सांख्यकारिका अस्माभिः अग्रे पठ्यते इदानीमपि नारब्धम्। तत्र कारिकायाम् ईश्वर कृष्णपादाः अपि वर्णयन्ति पुरुषार्थ ज्ञानमिदं गुह्यं परमर्षिणा समाख्यातं स्थित्युत्पत्ति प्रलयाश्चिन्त्यन्ते यत्र भूतानाम्। इदं पुरुषार्थ ज्ञानं कीदृश पुरुषार्थः? परम पुरुषार्थः आत्यंत पुरुषार्थः इति वा मोक्ष रूपः। तस्य पुरुषार्थस्य साधनमिदं ज्ञानम् अत्यन्तं गुह्यं परमर्षिणा कपिलेन समाख्यातम्। अस्मिन् ज्ञाने भूतानां स्थितिः उत्पत्तिः प्रलयाश्च विचार्यन्ते। एतत् पवित्रमग्र्यं मुनिरासुरयेऽनुकम्पया प्रददौ। एतत् अग्र्यम् अग्र्यम् इत्युक्ते अग्रे भवं श्रेष्ठम्। इदम् अत्यंत श्रेष्ठं ज्ञानम् कपिलः मुनिः अनुकंपया आसुरये प्रददौ। आसुरिरपि पंचशिखाय कपिलः आसुरये प्रोवाच आसुरिः पंचशिखाय इदं ज्ञानम् उपदिष्टवान्। स च भगवान् पंचशिखः बहुधा इदं तंत्रं कृतवान्। बहुधा इदं तंत्रं कृतवान् इत्यस्य किं तात्पर्यम्? अस्य तंत्रस्य नाम भगवता कपिलेन आसुरये अत्यन्तं संक्षेपेण उपदेश प्रदत्तः। आसुरिरपि तेन ज्ञानेन तस्य ज्ञानस्य मननेन चिन्तनेन विज्ञानं प्राप्य व्यक्ताव्यक्तज्ञ विज्ञानं प्राप्य संक्षेपतः एव पंचशिखाय ज्ञानं प्रदत्तवान्। भगवान् पंचशिखः अल्पमेधसां मनुष्याणाम् उपकाराय कल्याणाय इदमेव संक्षेपेण प्रतिपादितं यत् कपिलेन आसुरये
आसुरिणा च पंचशिखाय तत् विस्तृतं कृतवान् तच्च अतिविस्तृतं तंत्रं शिष्य परंपरा क्रमेण ईश्वर कृष्णेन अधिगतम् एतदार्याभिः इति कथयति भगवान् ईश्वर कृष्णः। इत्युक्ते सांख्यकारिका नामधेयाभिः आर्याभिः पुनः संक्षिप्तं कृतं कथं सिद्धांतं सम्यक् विज्ञाय तत्र पंचशिखेन प्रतिपादितं विस्तृतं ग्रंथं सम्यक् विज्ञाय तत्र प्रतिपादितान् सिद्धांतान् सम्यक् परिज्ञाय आर्यमतिना परिष्कृत बुद्धिना भगवता ईश्वर कृष्णेन संक्षिप्तं कृतं सांख्यकारिकायाम्। तत्र सांख्यतत्व कौमुदी इति सांख्यकारिकायाः यद् व्याख्यानं तत्र व्याख्याने उच्यते मुनिः कपिलः आसुरये अनुकंपया प्रददौ आसुरिरपि पंचशिखाय तेन बहुधा कृतं तंत्रम्। तत्र भगवतः पंचशिखस्यापि बहवः शिष्याः आसन् इति इतिहास पुराणादिषु श्रूयते। अस्य भगवतः पंचशिखस्य शिष्येषु जनकः दैवरात जनकः वशिष्ठः याज्ञवल्क्यः इत्यादयः आसन् इति प्रतिपादितं भवति। माठर वृत्तिः इति काचित् वृत्तिर्वर्तते सांख्यकारिकायाः। तत्र एवं शिष्य परंपरा आचार्य परंपरा वा सांख्य दर्शनस्य आचार्य परंपरा वर्तते। कपिलाद् आसुरिणा प्राप्तमिदं ज्ञानं ततः पंचशिखेन तस्मात् भार्गवोलूक वाल्मीकि हारीत देवल प्रभृति नागतम् ततस्तेभ्य ईश्वर कृष्णेन प्राप्तम्। तत्र एवं परंपरा नाम आचार्य परंपरा अस्ति। कपिलाद् आसुरिः आसुरेः पंचशिखः पंचशिखात् भार्गवः भार्गवाद् उलूकः उलूकाद् वाल्मीकिः वाल्मीकेः हारीतः हारीतात् देवलः इत्येवम्। अत्र वाल्मीकः इति मुद्रणप्रमादः भवति वाल्मीकिः ततः हारीतः हारीतात् देवलः एवं क्रमेण ईश्वर कृष्णेन प्राप्तम् इति उच्यते। युक्तिदीपिका इति काचित् टीका वर्तते सांख्यकारिकायाः। तत्र इयं परंपरा दृश्यते आचार्य परंपरा बहुभ्यो जनक वशिष्ठादिभ्यः समाख्यातं। किं तात्पर्यम् अस्याः टीकायाः इत्युक्ते इदानीम् अत्र पंचशिखाय तेन च बहुधा कृतं तंत्रम् इति उच्यते। बहुधा कृतम् इत्यस्य किं तात्पर्यम् तस्य व्याख्यानं करोति। बहुधा कृतं नाम बहुभ्यः जनक वशिष्ठादिभ्यः समाख्यातम्। तत्र जनकादिभ्यः अग्रे इयं परंपरा आचार्य परंपरा हारीत बाद्धली कैरात पौरिक ऋषभेश्वर पंचाधिकरण पतंजलि वार्षगण्य कौंडिन्य मूकः इत्येवं रूपेण शिष्य परंपरया ईश्वर कृष्णेन प्राप्तमिति युक्ति दीपिकायां तत्र हारीतः तस्य शिष्यः बाद्धलिः तस्य शिष्यः कैरातः। अत्र कैरातः पौरिकः इति जनद्वयम् अथवा कैरात पौरिक इति एक एव जनः इति विषये संशयः वर्तते। ममैव संशयः वर्तते किन्तु उभयथा वर्णयन्ति। कैरातः इति भिन्नः जनः पौरिकः इति भिन्नः जनः इति केचन वदन्ति। कैरात पौरिकः इति एक एव जनः इति अन्ये वदन्ति। ततः ऋषभेश्वरः ऋषभेश्वरात् पंचाधिकरण नामधेयः विद्वान् अथवा आचार्यः
तस्य शिष्यः पतंजलिः, तस्य शिष्यः वार्षगण्यः, तस्य शिष्यः कौंडिन्यः, तस्य शिष्यः मूकः इत्येवं रूपेण अग्रे गच्छति। इदानीम् अयमेव पतंजलिः योगसूत्रकारः इति मन्यते। एवं तस्यैव शिष्यः वार्षगण्यः इति कस्यचित् नाम अथवा तद् वार्षगण्य इति गोत्रम् इति विषयेपि संशयो वर्तते, किन्तु वार्षगण्यः सांख्यपरम्परायाम् अत्यन्तं प्रपूजितः आचार्यः भवति, यद्यपि तस्य ग्रन्थादिकं न उपलभ्यते। महाभारतस्य शान्तिपर्वणि एवं लिख्यते, अत्राप्युदाहरन्तीमम् इतिहासं पुरातनं जैगीषव्यस्य संवादम् असितस्य च। जैगीषव्यं महाप्राज्ञं धर्माणाम् आगतागमम् अक्रुध्यन्तम् अरिष्यन्तम् असितो देवलो ब्रवीत्। वार्षगण्यः अस्य जैगीषव्यस्य शिष्यः आसीत् इत्यपि कुत्रचित् वर्णितं भवति। इदानीं तादृशः वार्षगण्यः अवश्यमेव पतञ्जलेः शिष्यः भवितुं नार्हति। तर्हि अयं वार्षगण्यः तावत् वार्षगण्ये अन्यः वार्षगण्यः जैगीषव्यस्य शिष्यात् भिन्नः अन्यः वार्षगण्यो भवति अथवा वार्षगण्य गोत्रोद्भवो भवति इति तत्र भगवतः पाणिनेः अष्टाध्याय्यामपि वृषगण शब्दात् गर्गादिभ्यो यञ् इति सूत्रेण यञ् प्रत्ययं कृत्वा वृषगणस्य अपत्यं वार्षगण्यः इति व्याख्यानं लभ्यते। इदानीं पतञ्जलिः भगवतः पाणिनेः परतरश्चेत् तत्र अयं वार्षगण्यः तर्हि अवश्यमेव गोत्रवाचकः इति वक्तुं शक्यम्। एवञ्च अन्यत्र सांख्य तत्वस्य आचार्य परंपरायाम् एतादृशानां ऋषीणां नामानि लभ्यन्ते। वोढुः, सनकः, सनन्दनः, सनत्कुमारः, सहदेवः, प्लुतिः, पुलः, भृगुः, आङ्गिरसः, मरीचिः, क्रतुः, दक्षः, अत्रिः एते सर्वेपि सांख्यस्य आचार्य परंपरायाम् आसन् इति उच्यते। अस्माभिः मंगलाचरणेपि सनकादीनां वोढु पंचशिखादीनां तावत् स्मरणं क्रियते एव। एवं अस्य वार्षगण्यस्य तावत् महाभारते योगसूत्रस्य भाष्ये अपि उल्लेखः वर्तते। किमर्थं वार्षगण्यस्य विषये एतावत् चर्चा क्रियते इत्युक्ते प्रायः अयं वार्षगण्यः एव ईश्वरकृष्णस्य गुरुः आसीत् इति केचन कथयन्ति। तत्र एवं महाभारते वर्णना दृश्यते। पंचविंशं यदेतत्ते प्रोक्तं ब्राह्मण सत्तम तदहं न तथा वेद्मि तद्भवान् वक्तुमर्हति। जैगीषव्यस्य असितस्य देवलस्य मया श्रुतं पराशरस्य विप्रर्षेर्वार्षगण्यस्य धीमतः भिक्षोः पंचशिखस्यास्य कपिलस्य शुकस्य च गौतमस्यार्ष्टिशेणस्य गर्गस्य च महात्मनः नारदस्यासुरेश्चैव पुलस्त्यस्य च धीमतः सनत्कुमारस्य ततः शुक्रस्य च महात्मनः कश्यपस्य पितुश्चैव पूर्वमेव मया श्रुतं तदनन्तरं च रुद्रस्य विश्वरूपस्य धीमतः। एते सर्वे अपि सांख्य परंपरायाः आचार्याः आसन् अत्र वर्णिताः सर्वे इति महाभारत प्रमाणात् व्याख्यातुं शक्यम्। यत् आलोच्यमानमासीत् अयं भगवान् ईश्वर कृष्णस्तावद् वार्षगण्यस्य शिष्यः इति केचन कथयन्ति। अस्याः सांख्यकारिकायाः अथवा आसाम कारिकाणां मान्दारिन् भाषायाम् अनुवादः कृतः षष्ठशताब्द्यां। मान्दारिन् इति चीनी भाषायाः नाम चीना भाषायाम् अस्य अनुवादः कृतः, चाइनीस् भाषायां। यः मान्दारिन् भाषायाम् अथवा चाइनीस् भाषायां कारिकाणाम् अनुवादं कृतवान् सः भवति परमार्थनामा भिक्षुः, बौद्धः आसीत् अयम्।
तस्य मते अयं वार्षगण्यः ईश्वरकृष्णस्य शिष्यः ईश्वरकृष्णस्य गुरुः आसीत् इति सः वर्णयति। यद्यपि तत्र बहूनां विदुषां सहमतिर्नास्ति। एवं भवितुमर्हति ईश्वरकृष्णस्य यः गुरुः सः वार्षगण्य गोत्रोद्भवः आसीत् इति वक्तुं शक्यते। इदानीम् ईश्वरकृष्णाद् अर्वाचीनाः के सांख्याचार्याः आसन् तत्र अन्यतमः भवति विन्ध्यवासनामधेयः। इतोपि अग्रे ईश्वरकृष्णात् परवर्तिनाम् आचार्याणां केषाञ्चन वर्णनं करिष्यामः। अपि च अत्र सांख्यकारिकायां सामान्यतः के विषयाः वर्णिताः सन्ति तस्य विषये सांख्यकारिकायाः सामान्य परिचयादि विषये अपि अग्रे चर्चा प्रवर्तिष्यते। अद्य अत्र उपसंहरामः। यदि प्रश्नाः सन्ति तर्हि पृच्छन्तु। नमस्ते, पृच्छामः। अवश्यम् अवश्यम्। अधुना परंपरा वर्तते वा? सांख्यपरम्परा अधुनापि वर्तते। कुत्र? कृपया नाम वदति वा? अग्रज, अहं धनेशः। धनेशः, अहं तथा चिन्तितवान् भवतः ध्वनिं श्रुत्वा। तथापि इदानीमपि यं सांख्यपरम्परा वर्तते, एकः एव आश्रमः अस्ति सांख्याचार्याणां। सम्प्रति तत्र बिहारराज्ये यत् मधुपुर इति स्थानमस्ति, तत्र कपिलमठः अथवा कापिलमठः इति कश्चन मठः अस्ति। तत्र शुद्ध सांख्यपरम्परा इदानीमपि जीवति। स एक एव मम ज्ञानानुसारेण। एवं, धन्यवादः। महोदय, इष्टिमन्त्रः नाम कः? इष्टिमन्त्रः इत्युक्ते तत्र प्रायः एवं चिन्त्यते, कश्चित् मन्त्रः तावद् उपदिष्टः आसुरिणा पञ्चशिखाय अथवा कपिलेन आसुरये, तस्य मन्त्रस्य जपेन इति एकविधं व्याख्यानम्। अथवा तत्र सहस्रवर्षव्यापी यत् सत्रं प्रचलति स्म, तस्मिन् सत्रे इष्टियागरूपेण कश्चन मन्त्रः कस्याश्चन कामनायाः प्राप्तये कश्चित् मन्त्रः जप्तः आसीत् इति वा तत्र उभयथा व्याख्यानं कर्तुं शक्यम्। धन्यवादः महोदय। एवं भवतां कृते किञ्चित् कार्यं दीयते। अभ्याससत्रे किञ्चित् अभ्यासः भवतामपि भवतु, केवलम् अस्माकमेव श्रमः मास्तु इति धिया। अद्य तद् आलोचितं, भगवतः कपिलस्य विषये किञ्चित् आलोचितम्, अपि च सांख्यदर्शनस्य परम्परा विषये किञ्चित् आलोचितम्। अत्र एकपुटात्मकं लेखं कपिलस्य विषये, एकपुटात्मकं लेखम् आचार्य परंपरा विषये भवन्तः विलिख्य दास्यन्ति। तत् एकपुटात्मकम् इति उच्यते, ततः अधिकं भवति चेदपि क्लेशः नास्ति, किन्तु बहु विस्तृतं मास्तु। सामान्यतः सहस्रशब्देभ्यः अधिकं न भवेत् इति अस्माकं मनीषा। तद् विलिख्य स्कैनिंग इति कृत्वा तत् PDF रूपेण भवन्तः समर्पयिष्यन्ति। अपि च कुत्रापि यदि संशयः वर्तते तथा प्रष्टुमपि शक्नुवन्ति। श्वः अपि अस्ति,
अथवा अत्र ईमेल द्वारा अपि प्रष्टुं शक्यम्। आचार्य, धनेशोऽस्मि। वदतु। तर्हि कश्चन समूहः वाट्सप् रीत्या अस्ति चेत् तत्र स्थापयामो वा कथम्? तत् वाट्साप् माध्यमेन मास्तु, एवं कथमिति श्वः सूचयामि। एकवारं विचारं कृत्वा भवतु। कदाचित् ईमेल माध्यमेन अथवा कथं तत् कर्तुं शक्यते अहं विचार्य श्वः सूचयिष्यामि। भवतु। एवम्। एवम् अन्यत् प्रष्टव्यं नास्ति चेत् अत्र समापयामः। ॐ शान्ति शान्ति शान्ति। श्रीरामकृष्णार्पणमस्तु। स्थापकाय च धर्मस्य सर्वधर्मस्वरूपिणे अवतारवरिष्ठाय रामकृष्णाय ते नमः। रामकृष्णाय ते नमः।